अथ दशलकारार्थाः प्रतिपाद्यन्ते। दशलकारार्थाः इति स्वभावतः एवमुच्यते लकारार्थाः इति। अत्र तु शीर्षकम् एवं दत्तम्। अथ दशलकार आदेशार्थनिरूपणम् इति। दशलकार आदेशार्थनिरूपणम् इति। तथा च अत्र प्रथमं वैयाकरणानां मतं प्रतिपाद्यते। वैयाकरणानां मते च लकाराणाम् अर्थः न उच्यते, अपि तु लकार आदेशानामेव अर्थः उच्यते इति। प्रथमं तावत् तत्र दशलकाराः लट् लिट् लुट् लृट् लेट् लोट् लङ् लिङ् लुङ् लृङ् इति। तत्र लिङ् इति लकारः द्विविधः भवति। विधिलिङ् आशीर्लिङ् चेति। लेट् लकारस्तु वेदे एव उपलभ्यते, लोके प्रयोगः नास्ति। एवं दशलकाराः तत्र भवन्ति। तेषां लकाराणां तिप्तश्चि सिप्तस्थ मिप्वस्मस् तादां च धासाधां ध्वम् इट् वहि महिङ् इति आदेशाः विधीयन्ते। तिप्तश्चि सिप्तस्थ मिप्वस्मस् तादां च धासाधां ध्वम् इट् वहि महिङ् इति। नव आदेशाः परस्मैपदेषु, नव आदेशाः आत्मनेपदेषु च विधीयन्ते। तिप्पतस झि सिप्पथस ध मिप्पवस मस इति परस्मैपद प्रत्ययाः इत्युच्यन्ते। लकारस्य आदेशाः तिबादि प्रत्ययाः। ता आदां च धासाधां ध्वम् इट् वहि महिङ् इति आत्मनेपद प्रत्ययाः। तत्र प्रथममेव उक्तं लकारार्थविचारः इति न उच्यते, अपि तु लकार आदेशार्थविचारः इति उच्यते इति। तत् किमर्थमेवम् उक्तम् इति चेत् तत्र उच्यते यद्यपि लकाराणामेव अर्थनिरूपणं तार्किकैः कृतं, तथापि उच्चारित एव शब्दो अर्थप्रत्यायको न अनुच्चारित इति भाष्यात् लोके तथैव अनुभवच्च तदादेश तिङाम् अर्थो निरूप्यते इति। यद्यपि लकाराणामेव अर्थनिरूपणं तार्किकैः कृतं, नैयायिकैः कृतं। नैयायिकैः लकाराणामेव अर्थनिरूपणं कृतं। लट् लिट् इत्यादि लकाराणामेव अर्थनिरूपणं कृतं। कुतः इति चेत् तत् लाघवं वर्तते इति तेषाम् अभिप्रायः। तिबादीनां बहुत्वात् तत्र शक्तिस्वीकारे गौरवं वर्तते। लकारे शक्तिस्वीकारे तु लत्वेन रूपेण शक्तिः स्वीक्रियते, लत्वेन रूपेण शक्तत्वं स्वीक्रियते इति तत्र लाघवं वर्तते इति नैयायिकानाम् अभिप्रायः। एवं च लाघवस्य विद्यमानत्वात् ते लकारार्थनिरूपणं कुर्वन्ति। वैयाकरणैः तु लकार आदेशार्थनिरूपणं क्रियते। लकाराणाम् आदेशः पूर्वोक्तरीत्या लट् लिट् इत्यादि सर्वेषामपि लकाराणां तिपादयः आदेशाः भवन्ति। तत्र अत्र तेषां भिन्नभिन्न आदेशाः पुनरपि भवन्ति। नल्ल दुस उस इत्यादयः। इदानीं सामान्येन उच्यते तिपादयः प्रत्ययाः तत्र आदेशत्वेन भवन्ति।
തേഷാം അർത്ഥവിചാരः ക്രിയതേ ഇതി വൈയാകരണാः. തഥാ ച കോ ഭേദः ലകാരാണാമേവ അർത്ഥഃ നൈയായികൈः ഉച്യത്തെ വൈയാകരണൈः തു ലകാരാണാം ആദേശഭൂതാനാം തിപാദീനാം അർത്ഥഃ ഉച്യത്തെ ഇതി. കഃ വിശേഷः കുതः ലകാര ആദേശഭൂതാനാം തിപാദീനാം അർത്ഥഃ ഉച്യത്തെ ഇതി ചേത് തത്ര കാരണമുക്തം ഉച്ചാരിതേവ ശബ്ദഃ പ്രത്യായകഃ ന അനുച്ചാരിതഃ ഇതി. ഉച്ചാരിത ഏവ ശബ്ദഃ പ്രത്യായകഃ ബോധകഃ. ഉച്ചാരിത ഏവ ശബ്ദഃ ബോധകഃ, അനുച്ചാരിത ശബ്ദസ്തു ബോധകോ ന ഭവതി. തഥാ ച പ്രയോഗേ കേഷാമുച്ചാരണം വർത്തതെ. ഭവതി ഭവതഃ ഭവന്തി, ഗച്ഛതി ഗച്ഛതഃ ഗച്ഛന്തി, ഏതദേതേതേതന്തെ ഇത്യാദൗ പ്രയോഗേ തിപാദീനാമേവ ശ്രവണം വർത്തതെ, തിപാദീനാമേവ ഉച്ചാരണം വർത്തതെ. അതഃ ഉച്ചാരിത ഏവ ശബ്ദഃ പ്രത്യായകഃ, ഉച്ചാരിത ഏവ ശബ്ദഃ ബോധകഃ ഇത്യുക്തത്വാത് തിപാദയഃ ഏവ ബോധകാഃ. ലകാരः കുत्रापि न उच्चार्यते, लकारः श्रूयते, लकारः विधीयते. तत्र कर्तरिकृत इति सूत्रात् कर्तरि इत्यनुवृत्य लकर्मणि च भावे च कर्मकेभ्यः इति सूत्रेण लकारः कर्तरि कर्मणि भावे च विधीयन्ते. लकाराः कर्तरि कर्मणि भावे च विधीयन्ते. तत्र सकर्मकेभ्यः धातुभ्यः कर्तरि कर्मणि च, अकर्मकेभ्यः धातुभ्यः कर्तरि भावे च. एवं यद्यपि लकाराः लडादयः पुनरपि वर्तमाने लट् परोक्षे लिट् इत्यादि सूत्रेण तत्तदर्थेषु तत्तद् लकाराः विधीयन्ते, परन्तु तेषां श्रवणं नास्ति, तेषाम् उच्चारणं नास्ति. लट् इति वर्तमाने लट् इत्युच्यते. तत्र लड्रूपेण कुत्रापि लौकिके प्रयोगे उच्चारणं नास्ति, श्रवणं नास्ति. लौकिके प्रयोगे तिपादीनामेव उच्चारणं वर्तते. अतः उच्चारितेव शब्दः प्रत्यायकः बोधकः न अनुच्चारितः इति भाष्यकारेण उक्तत्वात् तिपादीनाम् एव अर्थः अत्र निरूप्यन्ते. तिपादीनां लकार आदेशभूतानां प्रत्ययानाम् एव अर्थः निरूप्यन्ते. अतः शीर्षके एव अथ दशलकार आदेशार्थनिरूपणम् इत्युक्तम्. किञ्च न केवलम् उच्चारितः शब्दः प्रत्यायकः न अनुच्चारितः इत्येतदेव कारणम्, अपि तु लोके भवति भवतः भवन्ति, गच्छति गच्छतः गच्छन्ति इत्यादि तिपाद्यन्ताः एव शब्दाः प्रयुज्यन्ते. तादृशशब्दादेव इतरेषां लौकिकानां जनानाम् अर्थबोधश्च भवति. भूधातोः लट् भवति इत्युक्तौ जनानां तत्र अर्थबोधः न स्यात्, केवलं वैयाकरणानामेव अर्थबोधः. गच्छति इत्युक्तौ तु एककर्तृकं गमनम् इत्यत्र इति अवैयाकरणानामपि साधारणजनानामपि अर्थबोधः भवति. रामः गच्छति इत्युक्तौ अर्थः विद्यते. देवदत्तः पचति इत्युक्तौ तत्र अर्थः वर्तते. एवं देवदत्तः गच्छति, चैत्रः पचति इत्यादि तिपादिभ्यः एव साधारणजनानाम् अर्थबोधः इत्यपि हेतोः तिपादीनामेव अत्र प्रकरणे अर्थः उच्यते, न तु लडादीनां लकाराणाम् इति. यद्यपि लकाराणामेव अर्थनिरूपणं तार्किकैः कृतं, तथापि उच्चारितेव शब्दो अर्थप्रत्यायकः बोधकः
न अनुच्चारितः इति भाष्योक्तेः तथैव अनुभवाच्च तथैव अनुभवाच्च इत्यस्य लोके तथैव अनुभवाच्च लोके साधारणानां जनानां तथैव अर्थबोधात् च इति तद् आदेश तिङाम् अर्थो निरूप्यते। एवं तर्हि तिपादीनाम् अर्थः अत्र निरूप्यते। परन्तु वर्तमाने लट् इति सूत्रं वर्तते। तत्र लकर्मणि च भावे च कर्मकेभ्यः इति सूत्रं वर्तते। तत्र कर्तार्थः कर्मार्थः भावः अर्थः वर्तमानकालोऽपि अर्थः इत्यादयः लकाराणामेव अर्थत्वेन सूत्रे दृश्यते। सूत्रं कथं वर्तमाने लट् इत्येव, तथा च वर्तमानत्वरूप अर्थः लडः एव लकारस्यैव। तद्वत् लकर्मणि च भावे च कर्मकेभ्यः इति सूत्रेण कर्तरि लकारः विधीयते, कर्मणि लकारः विधीयते, भावे लकारः विधीयते इति कर्त कर्म भाव इति लकाराणाम् अर्थत्वेन प्रतिपद्यते, न तु तिवादीनाम् अर्थत्वेन। तत् कथम् इति चेत् अस्माभिरुच्यते, वैयाकरणैः उच्यते तिवादीनामेव अर्थः इति, तिवादीनामेव अर्थः अत्र निरूप्यते इति। परन्तु तिपादीनाम् अर्थः निरूप्यते इत्युक्तौ विधानं कथं स्यात्? विधानं लकाराणामेव विधानं, कर्ता कर्म इत्याद्यर्थः लकाराणाम् एव, वर्तमानत्व भूतत्वादयोऽपि लकाराणाम् एव। तादृशविधिः कथम् इति संशयः स्यात्। तत्र उच्यते वर्तमाने लट् इत्यादि विधायक लकर्मणि इति शक्तिग्राहकसूत्राणाम् आदेशार्थं स्थानिनि आरोप्य प्रवृत्तिः इति। आदेशार्थं स्थानिनि आरोप्य प्रवृत्तिः। वस्तुतः अर्थः आदेशस्य एव। आदेशार्थं स्थानिनि लकारे आरोप्यते। स्थानी लकारः तिपादयः आदेशाः, वस्तुतः अर्थः आदेशानामेव, आदेशानाम् अर्थः स्थानीभूते लकारे आरोप्य किमुच्यते? वर्तमाने लट् इत्युच्यते, लकर्मणि भावे च भावे च इति उच्यते। एवं च वर्तमाने लट् इति सूत्रेण वर्तमानत्वरूप अर्थः लकारस्य उच्यते। तत्र किम् अस्माभिः वक्तव्यं? वर्तमानत्वरूप अर्थः ति तस् अन्ति इति प्रत्ययानां वर्तते। तादृश अर्थः लकारे लट् रूपे लकारे आरोप्यते। तद्वत् भवति भवतः भवन्ति इत्यादौ प्रत्ययानां कर्तार्थः, पठ्यते इत्यादौ प्रत्ययार्थः कर्म प्रत्ययार्थः, सुप्यते इत्यादौ प्रत्ययार्थः भावः। एवं च तत्र गच्छति इत्यादौ प्रत्ययार्थः कर्ता, पठ्यते पाठः इत्यादौ प्रत्ययार्थः कर्म, सुप्यते स्थीयते इत्यादौ प्रत्ययार्थः भावः इत्यादि प्रत्ययार्थे प्रत्यये वर्तमानः कर्त्राद्यर्थः स्थानिनि लकारे आरोप्यते। लकारे आरोप्य लकारः कुत्र विधीयते? तस्मिन् अर्थे विधीयते इति। तत्र प्रमाणं च वर्तते। आदेश स्थान्यर्थाभिधानसमर्थस्यैव आदेशत्वम् इति अस्माभिः बहुधा उक्तं। स्थान्यर्थ अभिधानसमर्थस्यैव आदेशत्वं। स्थानिनः यः अर्थः तस्य अर्थस्य अभिधाने सामर्थ्यं यस्य वर्तते तस्यैव आदेशत्वं। तथा च तिपादीनाम् अर्थः लकारस्य अर्थः च एक एव।
तत्र मतभेदः एव वर्तते। नैयायिकानां मते लकाराणाम् अर्थः इति, अस्माकं मते तु तिपादीनाम् अर्थः इति। तिपादीनां यः अर्थः सः लकारे आरोप्य वर्तमाने लट् इत्यादयः विधीयन्ते इत्यायातम्। वर्तमाने लट् इत्यादि विधायकं लकर्मणि इति शक्तिग्राहकसूत्राणां लकर्मणि च भावे च कर्मकेभ्यः इत्यादि शक्तिग्राहकसूत्राणाम् आदेशार्थं स्थानिनि आरोप्य प्रवृत्तिः। तत्र संख्याविशेषः, कालविशेषः, कारकविशेषः, भावः, लादेशमात्रस्य आदेशाः। लादेशमात्रस्य आदेशाः, न तु लकारस्य आदेशाः। लादेशमात्रस्य, लादेशः तिपादयः, लादेशः तिपादयः, तिपादिमात्रस्य आदेशः। सर्वत्रापि सर्वत्रापि सर्वस्मिन् लकारेपि एतादृशाः अर्थाः, लकारस्य अर्थाः तिपादीनां वर्तन्ते इति। कीदृशार्थाः? संख्याविशेषः, संख्याविशेषः एकत्व द्वित्वादयः, अतः विशेष इत्युच्यते। संख्याविशेषः एकत्व द्वित्वादयः। कालविशेषः वर्तमानत्वम्, अनद्यतनभूतत्वं, परोक्षत्वम् इत्यादि कालविशेषः। कारकविशेषः कर्ता, कर्म इत्यादि कारकविशेषः। भावः, भावः केवलं धात्वर्थः। तथा च सर्वेषामपि तिपादीनां प्रत्ययानां, कृत्स्नानां तिपादीनां प्रत्ययानां, सर्वत्र विद्यमानानां तिपादीनां प्रत्ययानां संख्याविशेषः एकत्वादयः, कालविशेषः वर्तमानत्वभूतत्वादयः, कारकविशेषः कर्ता, कर्म च तद्वत् भावः केवल भावार्थः, केवल धात्वर्थः इत्यादिकं वर्तते इति। तत्र संख्याविशेषः, कालविशेषः, कारकविशेषः, भाव, लादेश मात्रस्य आदेशः तिपादीनां सर्वेषाम् अर्थः। तथा हि लडादेशस्य वर्तमानकालः। प्रथमम् अत्र कालविशेषः उच्यते। लडादेशस्य तिपः वर्तमानकालः अर्थः। प्रथमं वर्तमाने लट् इति सूत्रं। वर्तमाने लट् धात्वर्थ वर्तमानकाले वर्तमानकाले विद्यमानात् धातोः लट् स्यात्। वर्तमानकालार्थे विद्यमानात् धातोः लट् स्यात्। तथा च वर्तमाने लट् इत्युक्तत्वात् तदादेशभूतानां तिपादीनामपि तत्र वर्तमानत्वमर्थः भवति, गच्छति, पचति इत्यादि लड आदेशभूतानां तिपादीनां वर्तमानत्वम् अर्थः। लडादेशस्य वर्तमानकालः अर्थः। तत्र विशेषः उच्यते। शबादिसमभिव्याहारे कर्ता यक्चिन् समभिव्याहारे भावकर्मणि उभयसमभिव्याहारे एकत्वादि संख्या च अर्थः। अत्र संख्याविशेषोऽपि वर्तते। संख्याविशेषः, कारकविशेषः, कर्ता, कर्म इति। प्रथमं तावत् उच्यते सर्वेषां लकार आदेशानां तिपादीनां किं वर्तते? तिपादीनां एते अर्थाः सर्वत्र वर्तन्ते। तत्र कुत्र प्रकाशते इत्युच्यते लट् लकारस्य वर्तमाने लट् इति विधानात् वर्तमानत्वम् अर्थः प्रथमम् उच्यते। तत्र वर्तमानत्वम् अर्थः इति। तदनन्तरमुच्यते तत्र क्वचित् कर्ता अर्थः, क्वचित् तु कर्म अर्थः इति। कुत्र कर्ता अर्थः, कुत्र कर्म अर्थः? अस्माभिः ज्ञायते पचति इत्युक्तौ तत्र कर्ता अर्थः, पच्यते इत्युक्तौ कर्मार्थः इति ज्ञायते। तत् प्रमाणेन अत्र उच्यते।
कुत्र कत्र कर्तार्थः शबादि समभिव्याहारे कर्ता अर्थः शबादि समभिव्याहारे सर्वे धातवः प्रथमं दशगणेषु पठ्यन्ते धातवः तत्र सर्वत्र दशगणेषु पठ्यन्ते तत्र गणभेदात् विकरणभेदः भवति सः विकरणभेदः एव अत्र शप्शनादि इत्यनेन उच्यते तत्र विकरणाः एवं पठ्यन्ते भ्वादिगणपठितात् शप् इति विकरणप्रत्ययः कर्तरि शप् इत्युच्यते भ्वादिगणपठितेभ्यः धातुभ्यः शप् इति विकरणप्रत्ययः भवति भू तिप् इति स्थिते धातोः तिप् प्रत्ययस्य च मध्ये विकरणप्रत्ययः भवति शप् इति तदानीमेव भू आदि इत्यादि रूपं सिद्ध्यति एवं भ्वादिभ्यः शप् अदादिभ्यः तु तस्य शपः लुक् भवति आदिप्रभृतिभ्यः शपः इति तत्र शप् न श्रूयते शपः लुक् भवति अद् धातोः अत्ति इत्येव रूपं तत्र मध्ये विकरणप्रत्ययः नास्ति भवति इत्यादौ यदा आ इति विकरणप्रत्ययः श्रूयते तद्वत् अत्ति इत्यत्र विकरणप्रत्ययः नास्ति तस्य लुक् आदिप्रभृतिभ्यः शपः इति लुक् जुहोत्यादिगणे तु जुहोत्यादिभ्यः श्लुः इति श्लू इति लोभ एव उच्यते श्लू इति लोभस्य संज्ञा इत्येव यथा लुक् इति पूर्वं लोभस्य संज्ञा इति उक्तं तद्वत् श्लू इत्यपि परन्तु तत्र विशेषः श्लू शब्देन लुगि लोभे जाते तु तत्र धातोः द्वित्वं भवति अतः जुहोति इति रूपं होति इति न रूपम् अपि तु जुहोति इति रूपं हु धातोः द्वित्वं भवति इति एवं जुहोत्यादिभ्यः श्लुः दिवादिभ्यः शन् उदाहरणम् इदानीं न उच्यते दिवादिभ्यः शन् स्वादिभ्यः श्नुः तुदादिभ्यः शः रुथादिभ्यः श्रम् तनादिकृञ्भ्य उः अत्र विशेषः तनादिगणपठितधातुभ्यः कृञ्धातुभ्यश्च ऊः इति उ इति प्रत्ययः कृञ्धातुः तनादिगणे एव पठितः तथापि कृञ्धातोः प्रत्येकं ग्रहणं तत्र प्रयोजनं वर्तते तस्य अत्र आवश्यकता नास्ति इत्यनेन तद् न उच्यते तनादिग्रन्थ्यः ऊः क्र्यादिभ्यः श्ना चुरादिभ्यः निच् इति विकरणप्रत्ययाः उच्यन्ते तेषां विकरणप्रत्ययानां सन्निधाने तदुच्यते शबादि समभिव्याहारे इति शबादि समभिव्याहारः शबादि विकरणप्रत्ययानां योगः यत्र शबादीनां विकरणप्रत्ययानां योगः तत्र कर्ता अर्थः तत्र कर्ता अर्थः कस्य कर्तार्थः तिबादिप्रत्ययानां कर्ता अर्थः अतः देवदत्तः पचति चैत्रः गच्छति इति उच्यते तत्र गच्छति पचति इत्यत्र ति इति प्रत्ययः ति इति लट् लकारस्य आदेशभूतः प्रत्ययः ति इति तस्य ति इति प्रत्ययस्य कर्ता अर्थः तथा च भवति देवदत्तः पचति इत्यत्र देवदत्ताभिन्न एककर्तृकः पाकः इति सिद्ध्यति देवदत्ताभिन्न एककर्तृकः देवदत्तः इत्ययं पचति इत्यस्य कर्ता भवति कथं कर्तृत्वं सिद्ध्यति ति इति प्रत्ययस्य कर्ता अर्थः तथा च कर्तरि प्रयोगे ति इत्यादि प्रत्ययानां कर्ता अर्थः कर्तरि प्रयोगे इति मया उक्तं तत्र शबादिप्रत्ययाः शबादिविकरणप्रत्ययाः कुत्र एव भवति
कर्तरिप्रयोगे एव भवति। तथा च शपादिविकरणप्रत्ययाः कर्तरिप्रयोगे एव भवन्ति। तथा च कर्तरिप्रयोगे विद्यमानस्य ति इति प्रत्ययस्य ति तस् इत्यादि प्रत्ययानां कर्म न कर्ता अर्थः। यक्चिणादि समभिव्याहारे भावकर्मणि यक्चिणादि समभिव्याहारे भावार्थः कर्मार्थश्च वर्तते। भावकर्मणि यक् देवदत्तेन ओदनः पच्यते इत्युच्यते। देवदत्तेन ओदनः पच्यते। तत्र पच्यते इत्यत्र येते ते इति प्रत्ययः श्रूयते। ते इति प्रत्ययः विद्यते। तस्य कर्म अर्थः सदा लट् इति लकारस्य आदेशभूतः। तत्र कर्ति प्रत्ययस्य तत्र ते इति प्रत्ययस्य कर्म अर्थः। कुतः? यक् प्रत्यय समभिव्याहारात्। कर्मणि प्रयोगे सार्वधातुके यक् इति सूत्रेण यक् प्रत्ययः विधीयन्ते। कर्तरिप्रयोगे यदा शप् जातः तद्वत् कर्मणि प्रयोगे सार्वधातुके यक् इति सूत्रेण यक् प्रत्ययः विधीयते। तथा च पच या ते पच्यते इति रूपं सिद्ध्यति। पच धातुः सार्वधातुके यक् इति यक् प्रत्ययः पच या ते। अतः तत्र यक् समभिव्याहारात् सार्वधातुके यक् इति यक् प्रत्यय समभिव्याहारात् ते इति प्रत्ययस्य कर्मार्थः ते इति लडः आदेशस्य कर्म अर्थः। भावे प्रयोगेपि देवदत्तेन स्थीयते देवदत्तेन सुप्यते इत्यादावपि ते इति प्रत्ययस्य भावः अर्थः। भावः अर्थः। तत्रापि किं वर्तते? यक् प्रत्ययः वर्तते। पुनः यक् चिण् चिण् लुङि विधीयते। लुङि चिळि लुङि इति सूत्रेण चिळि प्रत्ययः विधीयते। चिळि प्रत्ययः तस्य च चिण् भावकर्मणोः इति सूत्रेण भावार्थे कर्मार्थे च चिळि प्रत्ययस्य चिण् आदेशः विधीयते। चिळि प्रत्ययस्य चिळि इत्यादेशस्य लकारादेशस्य चिण् प्रत्ययः विधीयते। चिण् आदेशः विधीयते चिण् भावकर्मणोः इति। सः चिण् इति श्रूयते। अपाजि आकारी इत्यादौ इकाररूपेण श्रूयते। तत्समभिव्याहारे च चिण् समभिव्याहारे च किं भवति? कार्थः भावार्थः अथवा कर्मार्थश्च सिद्ध्यति। तथा च यत्र चिण् चिण् सार्वधातुके यक् इति विधीयमानः यक् चिण् भावकर्मणोः इति विधीयमानः चिण् भावकर्मणोः इति विधीयमानम् आत्मनेपदं कुत्र? कर्मणि प्रयोगे भावे प्रयोगे च। तत्र प्रत्ययस्य लकारादेशभूतस्य प्रत्ययस्य ते इति श्रूयमाणस्य प्रत्ययस्य भावः कर्म च अर्थः इति। तथा हि लादेशस्य वर्तमानकालः शपादिसमभिव्याहारे कर्ता यक् चिण् समभिव्याहारे भावकर्मणि उभयसमभिव्याहारे एकत्वादि संख्या च अर्थः। उभयसमभिव्याहारे एवं च सर्वत्रापि कर्तरि वा कर्मणि वा भावे वा एकत्वादीनाम् अन्वयः। एकत्वादीनां कुत्र अन्वयः भवति इति संख्यायाः कुत्र अन्वयः भवति इति पश्चात् उच्यते। इदानीं देवदत्तः पचति इत्युक्तौ पचति इत्यत्र ति प्रत्ययस्य संख्या अर्थः। कर्तापि ति प्रत्ययस्य अर्थः। अतः तत्र ति इत्यत्र विद्यमाना एकत्वसंख्या ति इति प्रत्ययस्य अर्थभूते कर्तरि अन्वयति। कर्तरि विशेषणं ततः पश्चात् उच्यते। तदाह तत्र
वैयाकरणभूषणकारिक उच्यते। अत्र प्रमाणमुच्यते भवति गच्छति इत्यादौ कर्तार्थः वर्तते, पुनः संख्यापि तत्र वर्तते, वर्तमानत्वम् अर्थः वर्तते इत्यादि उक्तं। तत्र प्रमाणमुच्यते कारिकया फलव्यापारयोस्तत्र फले तङ्यक्षिणादयः व्यापारे शप्श्रमाद्यास्तु द्योतयन्त्याश्रयान्वयम् इति। फलव्यापारयोः तत्र फले तङ्यक्षिणादयः, तत्र फलव्यापारयोः फलव्यापारयोः धातुः इति वक्ष्यते। तत्र धातोः फलं व्यापारश्च अर्थः इति च वक्ष्यते। तयोः मध्ये फलव्यापारयोः मध्ये कुत्रचित् धातोः फलमर्थः, कुत्रचित् व्यापारः अर्थः, तयोः मध्ये तत्र तथा च फलव्यापारयोः इति निर्धारणे सप्तमी तयोः मध्ये इत्यर्थः। तयोः मध्ये तत्र तङ्यक्षिणादयः फले आश्रयान्वयं द्योतयन्ति। तङ्यक्चिणादयः फले आश्रयान्वयं द्योतयन्ति। पूर्वोक्त तङ् चिण् यक्, तङ् आत्मनेपदं, पच्यते सुप्यते इत्यादि आत्मनेपदं। तत् आत्मनेपदं तङ्, यक् सार्वधातुक यक्, चिण् चिन्भावकर्मणोः इति चिण्, एते फले आश्रयान्वयं बोधयति। फले आश्रयान्वयं फलस्य आश्रयः, फलाश्रयः, फलाश्रयः कर्म, फलाश्रयः कर्म, अतः कर्मबोधकाः इत्यर्थः। फले आश्रयान्वयं बोधयन्ति। फलाश्रयः कः तं फलाश्रयः यः तं बोधयति। फलाश्रयः कर्म भवति, अतः एते कर्मबोधकाः। आत्मनेपदं यक् चिण् इत्यादयः कर्मबोधकाः भवन्ति। येषां समभिव्याहारे कर्मणि प्रयोगः भवति, भावे प्रयोगोऽपि भवति। व्यापारे शप्श्रमाद्यास्तु, शप्श्रमाद्याः तु शप् श्रम इत्यादि पूर्वोक्तरीत्या विधीयमानाः शपादि विकरणप्रत्ययाः तु व्यापारे आश्रयान्वयं बोधयति इत्यर्थः। आश्रयान्वयं बोधयन्ति, फलस्य आश्रयं बोधयति। फलस्य आश्रयः फलाश्रयः कर्ता, फलाश्रयः कर्ता, व्यापाराश्रयः कर्म च भवति। तदा अतः फले आश्रयान्वयं बोधयन्ति इत्यस्य फलाश्रयस्य कर्मणः बोधक इत्यर्थः। व्यापारे आश्रयान्वयं बोधयति इत्यस्य च व्यापाराश्रयस्य कर्तुः बोधकः इत्यर्थः। एवञ्च पूर्वोक्तं साधु भवति। यत्र तङ्यक्षणादयः श्रूयन्ते तत्र कर्मणः बोधः, यत्र तु शप्श्रमाद्याः प्रत्ययाः श्रूयन्ते तत्र कर्तुः अर्थः इति यद् पूर्वोक्तं तत्र प्रमाणं वर्तते इति। फलव्यापारयोस्तत्र फले तङ्यक्षणादयः व्यापारे शप्श्रमाद्यास्तु द्योतयन्त्याश्रयान्वयम् इति। फलव्यापारौ तु धात्वर्थावित्युक्तमेव। फलव्यापारौ धात्वर्थौ, फलव्यापारयोः धातुः इति वक्ष्यते। धात्वर्थावित्युक्तमेव, इतः पूर्वमेव धात्वर्थप्रकरणे उक्तम्, अतः उक्तमेव इत्युच्यते। उक्तमेव तत्र तिङ्समभिव्याहारे तदर्थसंख्या तदर्थकारके विशेषणं। संख्यायाः अन्वयः उच्यते। संख्या कस्य विशेषणं, कुत्र विशेषणत्वेन अन्वयति, संख्याविशेषणत्वेन अन्वयति इति पूर्वमुक्तं। कुत्र अन्वयति, कुत्र विशेषणम् इति प्रतिपाद्यते। तत्र तिङ्समभिव्याहारे तदर्थसंख्या, तदर्थसंख्या तिङर्थसंख्या। तिङ्समभिव्याहारे पचति, पचतः, गच्छति, भवति इत्यादि तिङ्समभिव्याहारे तदर्थसंख्या, तिङर्थसंख्या तदर्थकारके विशेषणं, तिङर्थकारके विशेषणं।
तिप्प तस इत्यादि प्रत्यय समभिव्याहारे तिप्प तस इत्यादि प्रत्ययानां कर्ता अर्थः एकत्वादि संख्यापि तस्यैव अथवा तेषां तिपादीनामेव अर्थः एकत्वादि संख्यापि तिपादीनाम् अर्थः कर्तापि तिपादीनाम् अर्थः अतः समानप्रत्ययोपात्तत्वात् समानप्रत्ययः तिङ् इति समानः एक एव प्रत्ययः तस्य संख्यापि अर्थः कर्तापि अर्थः अतः समानप्रत्ययोपात्तत्वात् तिङर्थ संख्या तिङर्थे कर्तरि अन्वेति विशेषणतया अन्वेति अतएव अस्माभिः उच्यते भवति इति गच्छति इति एकवचनं तथा च कर्ता अपि एकवचनं देवदत्तः गच्छति इति एकत्वविशिष्टः देवदत्तः गच्छति इति गच्छति इत्यत्र एकति इति एकवचनम् अतः तत्र कर्तुरपि एकवचनं बालाः गच्छन्ति इत्युच्यते तत्र गच्छन्ति इत्यत्र बहुत्वं बालाः इत्यत्रापि बहुत्वम् एतत् सर्वं सर्वैरपि ज्ञायते तथापि प्रकरणेन उच्यते तत्र तिङ् समभिव्याहारे तदर्थसंख्या तदर्थकारके विशेषणं कालस्तु एवं कर्मणि प्रयोगे तु कथं देवदत्तेन तण्डुलः पच्यते बालैः ग्रामः गम्यते तत्र कथं गम्यते पच्यते इत्यादौ एकत्वसंख्या अतः कुत्रापि एकत्वसंख्या कर्मणि अपि कर्मवाचकशब्दादपि एकत्वसंख्या तण्डुलः पच्यते ग्रामः गम्यते इत्यादि रीत्या एवञ्च अदेव उच्यते कर्तरिप्रयोगे यथा कर्तरिप्रयोगे तिङ्वाच्य संख्यावत् कर्तुः संख्या भवति कर्मणि प्रयोगे तु तिङ्वाच्य संख्यावत् कर्मणः संख्या भवति इत्यादिकम् अतः उभय समभिव्याहारे एकत्वादि संख्या इत्यर्थः तत्र तिङ् समभिव्याहारे तदर्थसंख्या तदर्थकारके विशेषणं कालस्तु व्यापारे विशेषणम् इति कालोऽपि तिङर्थ एव वर्तमाने लट् इत्युच्यते लडः आदेशः भवति तिप्पतस् इत्यादयः तथा च कालोऽपि तिपः अर्थ एव देवदत्तः गच्छति इत्युक्तौ देवदत्तः पचति इत्युक्तौ सर्वत्रापि कालः तिङ् एव अर्थः कर्ता कर्म च तिङ् एव अर्थः तथा च कालस्यापि कुत्र अन्वयः अस्तु कर्तरि कर्मणि वा अन्वयः अस्तु इति यथा तिङ्वाच्या संख्या तिङ्वाच्ये कर्तरि अन्वेति विशेषणत्वेन अन्वेति तद्वत् तिङ्वाच्यः कालोऽपि कुत्र अन्वेतु कर्तरि अन्वेतु इति संशयः परन्तु एवं न भवति इत्युच्यते यद्यपि कालोऽपि तिङ्वाच्यः कर्तापि तिङ्वाच्यः तथापि कालः कर्तरि न अन्वेति कालः कुत्र अन्वेति व्यापारे एव अन्वेति व्यापारस्य आश्रयभूतः कर्ता व्यापारस्य आश्रयभूतः कर्ता तत्र आश्रयभूते कर्तरि कालः न अन्वेति अपि तु व्यापारे एव कालस्य अन्वयः यथा व्यापारस्य वर्तमानत्वे वर्तमानकालः व्यापारस्य अतीतत्वे तु भूतकालः व्यापारः यदि भविष्यति तर्हि तत्र भविष्यत्कालः इत्यादिरीत्या कालस्य व्यापारे एव अन्वयः न तु कर्तरि अन्वयः तत्र कर्तरि अन्वये को दोषः इति भूषणसारे उक्तं वर्तते यदि कालः कर्तरि विशेषणं तर्हि
പാകഃ അതീതഃ അഥവാ പാകഃ ന ആരബ്ധഃ പരന്തു ദേവദത്തഃ അത്ര വർത്തതെ. ദേവദത്തഃ കർത്ത അഥവാ ചൈത്രഃ കർത്ത യ കോപി ഭവതു. കർത്ത അത്ര വർത്തതെ. പാകോ ന ആരബ്ധഃ അഥവാ പാകഃ അതീതഃ. തദാനീമപി ദേവദത്തരൂപകർത്ത അത്ര വർത്തതെ ചൈത്രഃ അത്ര വർത്തതെ ഇത്യതഃ കാലസ്യ കർത്തരി അന്വയേ തത്ര വർത്തമാനകാലः സ്യാത്. പചതി ഇതി പ്രയോഗः സ്യാത്. പചതി പാകെ അതീതെ പാകെ ഭവിഷ്യതി വാ കഥം പ്രയോഗः സ്യാത്? പചതി ഇതി പ്രയോഗः സ്യാത്. കുതः? വർത്തമാനകാലः കർത്തരി അന്വയതി. കർത്ത അത്ര വർത്തതെ. अतः कर्त पचति इति प्रयोगः स्यात् इति दोषः. अतः कालः न कर्तुः विशेषणम् अपि तु व्यापारस्य विशेषणं. व्यापारे विशेषणत्वेन अन्वयति. तत्र तिङ्समभिव्याहारे तदर्थसंख्या तदर्थकारके विशेषणं कालस्तु व्यापारे तदाह फलव्यापारयोर्धातुराश्रयेतु तिङस्मृताः. फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् इति व्याख्यातमेव. तथापि सामान्येन केवलं सामान्येन अर्थः उच्यते. फलव्यापारयोः धातुः फलं व्यापारश्च धातुवाच्यः. फलं व्यापारश्च धातोः अर्थः फलव्यापारयोः धातुः. तदनन्तर तत्र स्मृताः इति वर्तन्ते. स्मृताः इत्यस्य एकवचनत्वेन विपरिणामं कृत्वा फलव्यापारयोः धातुः स्मृतः इति वक्तव्यं. फलव्यापारयोः धातुः स्मृतः. धातुः फलव्यापारयोः स्मृतः. फलं व्यापारश्च धातोरर्थः. आश्रयेतो तिङस्मृताः. आश्रये फलाश्रये व्यापाराश्रये च आश्रयेतु तिङस्मृताः इत्युक्ते तत्र स्मृताः इति बहुवचनमेव. आश्रयेतु तिङस्मृताः इत्युक्तौ कस्य आश्रये इत्याकाङ्क्षा स्यात्. तथा च फलव्यापारयोः इति पूर्वमुक्तत्वात् फलाश्रये व्यापाराश्रये च इत्यर्थः. तिङः फलाश्रये व्यापाराश्रये च स्मृताः इति. तिङां फलाश्रयत्वं व्यापाराश्रयत्वं च अर्थः. तिङाश्रयः फलाश्रयः कर्म व्यापाराश्रयः कर्ता च. तथा तिङां कर्म कर्ता च अर्थः. व्यापाराश्रयः कर्ता भवति फलाश्रयः कर्म भवति. तिपादयः आश्रये स्मृताः. अतः तिपादीनां प्रत्ययानां कर्ता कर्म च अर्थः इति. फले प्रधानं व्यापारः. फले प्रधानं व्यापारः फलं प्रति फले जननीये व्यापारः प्रधानं. वैयाकरणानां मते व्यापारः प्रधानम्. अत एव वैयाकरणानां व्यापारमुख्यविशेषः शाब्दबोधोऽपि भवति. फलं प्रति फले जननीये व्यापारः प्रधानं. तिङर्थस्तु विशेषणं. तिङर्थः तिङर्थः कर्ता व्यापारे कर्म च फले विशेषणम् उक्तं. तिङर्थः कालः संख्या कर्ता कर्म च तिङर्थाः. तेषाम् अन्वयः उक्त एव. एवं सामान्येन लकारादेशभूतानां तिवादीनाम् अर्थः उक्तः. लकारादेशभूतानां तिवादीनां सामान्येन अर्थः उक्तः. इदानीं तदनन्तरम् अयं संशयः. यदि फले प्रधानं व्यापारः इत्युच्यते फले जननीये व्यापारस्यैव प्राधान्यं भवति इत्युच्यते. यदि एवं व्यापारस्यैव प्राधान्यं भवति तर्हि व्यापारमुख्यविशेषः शाब्दबोध एव स्यात् वैयाकरणानां. परन्तु कर्मणि प्रयोगे कर्मणः अपि फलस्य अपि प्राधान्यं
फलस्यापि इति न फलस्य प्राधान्यं वर्तते कर्मणि प्रयोगे फलस्य प्राधान्यं वर्तते फलविशेषक शाब्दबोधोऽपि तत्र जायते इति नागेशमतं तत् कथं सिद्ध्यति तादृशबोधः न स्यात् इति संशयः फले प्रधानं व्यापारः इत्युक्तं तथा च व्यापारस्य प्राधान्यात् व्यापारमुख्यविशेषकबोधः एव स्यात् व्यापारमुख्यविशेषकबोधः अस्माकम् इष्टः परन्तु भाष्यप्रामाण्यमपि वर्तते भाष्यप्रामाण्यात् नागेशेन उच्यते कर्मणि प्रयोगे फलमुख्यविशेषकबोधोऽपि भवति इत्युच्यते तादृशबोधः न सिद्ध्यति यदि फले प्रधानं व्यापारः इति उच्यते इति संशयः तत्र समाधानम् उच्यते क्रियाप्रधानमाख्यातं भावप्रधानमाख्यातम् इति अस्माभिः उच्यते तदेव क्रियाप्रधानमाख्यातम् इति यास्कोक्तौ क्रियापदं करणव्युत्पत्त्या व्यापारपरं कर्मव्युत्पत्त्या फलपरम् इति बोध्यम् क्रियाप्रधानम् आख्यातम् इत्युच्यते तथा च आख्यातस्य आख्यातं तिङादि प्रत्ययः आख्यातस्य आख्यातप्रयोगे क्रियायाः वा आख्यातप्रयोगे फलस्य वा प्राधान्यं व्यापारस्य वा प्राधान्यं क्रियाप्रधानमाख्यातम् इत्यवोच्यते क्रियाशब्देन व्यापारस्य ग्रहणं भवति साधारणतया क्रिया व्यापारो भावना सैव उत्पादना सैव च क्रिया इत्युक्तत्वात् क्रियाशब्देन व्यापारस्यैव ग्रहणं भवति यदि व्यापारस्यैव ग्रहणं भवति तर्हि क्रियाप्रधानमाख्यातम् इत्यनेन व्यापारप्रधानमाख्यातम् इत्येव अर्थबोधः स्यात् तथा च कर्मणि किं न स्यात् फलस्य प्राधान्यं न स्यात् फलमुख्यविशेष्यत्वं न स्यात् अतः उच्यते तत्र क्रियाशब्देन क्रियाप्रधानमाख्यातम् इत्यत्र क्रियापदं करणव्युत्पत्त्या व्यापारपरं कर्मव्युत्पत्त्या फलपरम् इति करणव्युत्पत्तिः क्रियते अनया इति क्रिया क्रियते अनया इति क्रिया इति करणव्युत्पत्तिस्वीकारे क्रियाशब्दस्य व्यापारे इत्यर्थः क्रियते यया सा क्रिया इत्युक्तौ करणव्युत्पत्तिस्वीकारे क्रियाशब्दस्य व्यापारे इत्यर्थः व्यापारेण व्यापारे एव क्रियते अतः व्यापारे इत्यर्थः क्रियते या सा क्रिया क्रियते या सा क्रिया इति कर्मव्युत्पत्तिः स्वीक्रियते तर्हि तत्र क्रियाशब्दस्य फलम् अर्थः तथा च क्रियते यया सा क्रिया इति करणव्युत्पत्तिस्वीकारे क्रियाशब्दस्य व्यापारार्थः क्रियते या सा क्रिया इति कर्मव्युत्पत्तिस्वीकारे तु क्रियाशब्दस्य फलम् इति अर्थः तथा च क्रियाशब्देन व्यापारस्य ग्रहणं भवति फलशब्दस्यापि ग्रहणं भवति इति तथा च नागेशमते कर्तृप्रत्ययसमभिव्याहारे व्यापारस्य प्राधान्यं कर्मप्रत्ययसमभिव्याहारे फलस्य प्राधान्यं कर्तृप्रत्ययसमभिव्याहारे अर्थात् कर्तरिप्रयोगे व्यापारस्य प्राधान्यं कर्मप्रत्ययसमभिव्याहारे कर्मणि प्रयोगे फलस्य प्राधान्यम् इति क्रियापदस्य द्वेधा विग्रहस्वीकारात् व्यापारमुख्यविशेषकबोधोऽपि भवति फलमुख्यविशेषकबोधोऽपि भवति कर्तरिप्रयोगे व्यापारमुख्यविशेषकबोधः कर्मणि प्रयोगे तु फलमुख्यविशेषकबोधः इति तथा च ग्रामं गच्छति चैत्रः इत्यत्र एकत्वावच्छिन्न चैत्राभिन्नकर्तृको वर्तमानकालिको ग्रामाभिन्नकर्मनिष्ठो यः संयोगः तदनुकूलो व्यापारः इत्यर्थः ग्रामं गच्छति चैत्रः ग्रामं गच्छति चैत्रः इति कर्तृप्रत्यय समभिव्याहारे अर्थात्
कर्तरि प्रयोगे ग्रामं गच्छति चैत्रः इति कर्तृप्रत्ययसमभिव्याहारे कर्तरि प्रयोगे कीदृश अर्थबोधः भवति? व्यापारमुख्यविशेषकः शाब्दबोधः भवति। अतः एवमुच्यते एकत्वावच्छिन्न चैत्राभिन्नकर्तृकः। एकत्वावच्छिन्न इत्यस्य एकत्वविशिष्ट इत्यर्थः। एकत्वावच्छिन्न चैत्राभिन्न एकत्वविशिष्ट चैत्राभिन्न कर्तृकः। चैत्राभिन्नः यः चैत्राभिन्नः कर्ता यस्य सः चैत्राभिन्नकर्तृकः। एकत्वविशिष्टः चैत्रः तादृशचैत्राभिन्नः कर्ता यस्य सः एकत्वविशिष्टचैत्राभिन्नकर्तृकः। एकत्वावच्छिन्नचैत्राभिन्नकर्तृकः वर्तमानकालिकः। वर्तमाने लट्ट इत्युक्तत्वात् वर्तमानकालिकः ग्रामाभिन्नकर्मनिष्ठः। ग्रामाभिन्नं कर्म ग्रामाभिन्नकर्म ग्रामाभिन्नं कर्म ग्रामाभिन्नकर्म तन्निष्ठः ग्रामाभिन्नकर्मनिष्ठः यः संयोगः। संयोगः गमधातोः उत्तरदेशसंयोगानुकूलव्यापारः अर्थः। तथा च तत्र ग्रामाभिन्नकर्मनिष्ठः भवति संयोगः। संयोगः इति फलं कर्मनिष्ठः। कर्मनिष्ठः यः संयोगः तदनुकूलो व्यापारः। व्यापारस्य मुख्यविशेषत्वात् तदनुकूलो व्यापारः। एवञ्च अत्र व्यापारस्य स्वरूपमुक्तं एकत्वावच्छिन्न चैत्राभिन्नकर्तृको वर्तमानकालिको ग्रामाभिन्नकर्मनिष्ठो यः संयोगः तदनुकूलो व्यापारः इति व्यापारमुख्यविशेषकः बोधस्य स्वरूपम्। एतादृश अर्थः कथं सिद्ध्यति? चैत्रावच्छिन्नः चैत्रनिष्ठः चैत्रनिष्ठः अथवा न चैत्रनिष्ठः एकत्वावच्छिन्नः एकत्वावच्छिन्नः एकत्वविशिष्टः चैत्रः एकत्वविशिष्टः चैत्रः तादृशचैत्राभिन्नः कर्ता। चैत्र एव कर्ता। चैत्राभिन्नः कर्ता। चैत्राभिन्नः कर्ता यस्य सः चैत्राभिन्नकर्तृकः। तथा च चैत्राभिन्नकर्तृकः व्यापारः इति। चैत्राभिन्नकर्तृकः व्यापारः। पुनः कीदृशव्यापारः? वर्तमानकालिको व्यापारः। वर्तमाने लट्ट इति विधानात् वर्तमानकालिकः व्यापारः। पुनः कीदृशः? ग्रामाभिन्नकर्मनिष्ठः यः संयोगः तदनुकूलव्यापारः। ग्रामाभिन्नं कर्म ग्रामाभिन्नकर्म तन्निष्ठः भवति संयोगः। संयोगरूपं फलं तन्निष्ठं भवति। तादृश फल अनुकूल व्यापारः इति वाक्यार्थबोधः सम्पद्यते कर्तरि प्रयोगे कर्तृप्रत्यय समभिव्याहारे। कर्मप्रत्ययसमभिव्याहारे तु ग्रामो गम्यते मैत्रेण इत्यत्र तु मैत्रकर्तृक वर्तमानकालिक व्यापारजन्यो ग्रामाभिन्नकर्मनिष्ठः संयोगः इति बोधः। तत्र संयोगः फलं तस्य मुख्यविशेषत्वं संयोगः इति बोधः। संयोग इति बोधः फलविशिष्ट बोधः फलमुख्यविशेषक बोधः। ग्रामो गम्यते मैत्रेण इत्यत्र तु मैत्रकर्तृकं मैत्रः कर्ता यस्य सः मैत्रकर्तृकः। मैत्रकर्तृकः वर्तमानकालिकः। वर्तमाने लट्ट इति विधानात् वर्तमानकालिकः व्यापारजन्यः संयोगः। व्यापारः संयोगं जनयति। चैत्रस्य ग्रामेण सह संयोगं
व्यापारः जनयति। अत्र गमनादेव व्यापारादेव संयोगः भवति। अतः वर्तमानकालिकः व्यापारजन्यः संयोगः। पुनः कीदृशसंयोगः? ग्रामाभिन्नकर्मनिष्ठः। ग्रामाभिन्नं कर्म, तत् कर्मनिष्ठः संयोगः। एवञ्च फलभूतस्य संयोगस्य अत्र विशेषतया फल मुख्यविशेषतया शब्दबोधः इति। तत्र वर्तमानकाले एवम् अर्थे उक्ते। तथा च पूर्वं कः संशयः स्यात्? फले प्रधानं व्यापारः इत्युक्तौ व्यापारस्य प्राधान्यात् व्यापारमुख्यविशेषक एव शब्दबोधः स्यात्। कर्मणि प्रयोगे तु फलविशेषकोऽपि शब्दबोधः इष्टः तद् न सिद्ध्यति इति संशये जाते तत्र उच्यते क्रियाप्रधानमाख्यातम् इत्यत्र। क्रियाप्रधानम् आख्यातमित्यत्र क्रियाशब्दस्य क्रियते अनया इति क्रिया इति करणव्युत्पत्तिस्वीकारात् व्यापारस्य प्राधान्यं, क्रियते या सा क्रिया इति कर्मव्युत्पत्तिस्वीकारात् फलस्य प्राधान्यं। तथा च कर्तृप्रत्ययसमभिव्याहारे व्यापारविशेषक मुख्यविशेषकबोधः, कर्मप्रत्ययसमभिव्याहारे तु कर्म मुख्यविशेषकबोधः इति प्रयोगद्वयं सिद्ध्यति। व्यापारस्यापि प्राधान्यं सिद्ध्यति, फलस्यापि प्राधान्यं सिद्ध्यति। तत्र भाष्यप्रामाण्यमपि वर्तते। अत्र न उक्तं, परन्तु तत्र भाष्यप्रामाण्यं वर्तते। तत्र क्यजन्तप्रकरणे इष्टः पुत्रः, इष्यते पुत्रः इत्यादौ क्यच्च कुतो न भवति इति संशयो जातः। इष्टः पुत्रः, इष्यते पुत्रः इत्यत्र सुभात्मनः क्यच्च इति विहितः क्यच् प्रत्ययः कुतो न भवति इति संशयः जातः। तत्र उक्तम् इष्टः पुत्रः, इष्यते पुत्रः इति वाक्येन यस्य अर्थस्य प्रतीतिः तस्य अर्थस्य प्रतीतिः क्यजन्तेन न सिद्ध्यति इति। वाक्येन यस्य अर्थस्य प्रतीतिः तादृशप्रतीतिः क्यजन्तेन न सिद्ध्यति इति। क्यजन्ते उक्ते, क्यजन्ते जाते क्यच् प्रत्यये कृते व्यापारस्य प्राधान्यं, क्यच् प्रत्यये कृते व्यापारस्य प्राधान्यं। वाक्येन तु इष्टः पुत्रः इत्यादि वाक्येन तु कर्मणः प्राधान्यम् इति भाष्ये उक्तत्वात् कर्म मुख्यविशेषकबोधोऽपि अस्ति इति स्वीकरणीयम् इति।